मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानं वर्षिष्ठान्ते वशदृशिकरे रामृतं ब्रह्मनिष्ठैः आचार्येन्द्रं गर्गलितचिन्मुद्रमानन्दरूपं स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषण्णं सकलमुनिजनानां ज्ञानदातारवारात् त्रिभुवनगुरुवेशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं व्रतरोन्मूले वृद्धाः शिष्याः गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्नसंशयाः निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकभूतये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ विश्वं दर्पणदुष्यवारणगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यस्साक्षात् गुरुते प्रबोधसमये स्वात्मानमेवात्मयं तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये बीजस्सान्तरिवाङ्कुरो जगदिदं प्राग्निर्विकल्पं पुनः मायाकल्पितदेशकालकरण वैचित्र्यचित्रीकृतं मायावेव विजृम्भयात्यपिवः योगे वै स्वेच्छया तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकवसत्कल्पात्मकं भासते साक्षात् तत्त्ववसीति वेदवचसा यो बोधयत्याश्रितान् यस्साक्षात् कारणाद्भवेन पुनरावृत्तिर्भवाम्भोरितो तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये नानाच्छिद्रकठोधरस्थित महादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ध्यानामीति तमेव भान्तमनुभास्येतत्समस्तं जगत् तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि जलां बुद्धिं च शून्यं विदुः स्त्रीबालान्धजडोपास्तवः विधि भ्रान्ता वृषम्वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दु सदृशो मायासमाच्छादनात् सन्मात्रः कर्णोपसंहरणतो यो भूत्सुषुप्तभूमां प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये बाल्याद्विश्वपि जागृतातिषु तथा सर्वास्वस्थास्वभे व्यावृत्तास्वरवत्तमानवः विद्यन्तं स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां यो मुद्रया भद्रया तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामिसम्बन्धतः शिष्याचार्यतया तथैव पितृपुत्रानात्मना भेदतः स्वप्ने जागृति वा य एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये भूरम्भां स नलो निलोम्बरमः नादो हिमांशुः भूमाम् इत्याभाति चराचरात्मकमिदं यस्यैव भूत्यष्टकं नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्मात् विभो तस्मै श्रीगुरुवोत्तये नमः। इदं श्रीदक्षिणामूर्तये सर्वात्वत्वमिति स्फुटीकृतमिदं यस्मादमुस्मिस्तवे तेनास्वाश्रवणात् तत्थवर्णाध्यानाच्च सङ्कीर्तनात् सर्वात्वत्वमहाविभूतिसहितं साधीश्वरत्वं सुतः सिद्ध्येतु तत्पुनरष्टदा परिणितं ऐश्वर्यमव्याहतम्।